नमस्कारः, सुप्रभातम्। अद्यतनी वार्ताः। विदेशी महिला पर्यटका मन्दिरे प्रविष्टा। पुनः जगन्नाथमन्दिरे विदेशी महिला प्रविष्टा आसीत्। शनिवासरे प्रातः एका विदेशी महिला पर्यटका पुर्यां जगन्नाथमन्दिरे प्रविष्टवती। 22 सोपानतः एकेन सेवायतेन चिह्निता आसीत्। तया सह एकः युवकः अपि आसीत्। तौ द्वौ सिंहद्वार आरक्षिणा निबद्धौ आस्ताम्। सिंहद्वार आरक्षी तेषां परिचयः विषये पृच्छति स्म। सिमिलिपालः अफीमकृषेः अभयारण्यः अभवत्। मयूरभञ्ज जिल्लायाः सिमिलिपालः अधुना अफीमकृषिः अधिकं भवति। शुक्रवासरे चतुर्थवारं सिमिलिपाल अभयारण्ये बृहत् प्रमाणेन आक्रमणम् अभवत्। अबकारी विभागस्य अधिकारिणा तहसीलदारस्य उपस्थित्याम् आक्रमणः अभवत्। अनेन अफीमकृषेः च नष्टः अकरोत्। विश्वे पृथिवीशक्तिः आचरिता भविष्यति। पृथिव्याः कृते 1 घण्टा अद्य 8:30तः 9:30पर्यन्तं पृथिवीघण्टा 1 घण्टां यावत् सम्पूर्णे विश्वे आचर्यते। जलवायुपरिवर्तनस्य ऊर्जासंरक्षणस्य च सन्देशेन पृथिवीघण्टा पोषणं क्रियते। अस्य अभियानस्य समर्थने जनाः स्वगृहेषु कार्यालयेषु च 1 घण्टां यावत् विद्युत् निष्क्रियं कर्तुम् आहूताः सन्ति। केजरीवालस्य कारावासविषये जर्मनी देशस्य टिप्पणी। दिल्ली मुख्यमन्त्री अरविन्द केजरीवालस्य कारावासविषये जर्मनी विदेशमन्त्रालयेन कृताः टिप्पण्याः विषये भारतेन गभीरा अप्रसन्नता प्रकटिता। शनिवासरे केन्द्रसर्वकारेण जर्मनी दूतावासस्य उपप्रमुखाय जॉर्ज एन्चेप्लर् इत्यस्मै भारतस्य आन्तरिककार्याणां विषये टिप्पणीं कर्तुं सूचना प्रेषिता। उच्चशिक्षिता युवतयः मादकद्रव्यस्य व्यापारं कुर्वन्ति स्म। भुवनेश्वरस्य 2 युवत्यौ शनिवासरे आरक्षिणा गृहीतौ। तेभ्यः 26 लक्षरूप्यकाणां शेतविषः आरक्षिणा गृहीतः। प्रारम्भिक अन्वेषणानुसारं ते भुवनेश्वरे धनदेयं गृहं स्वीकृत्य औषधव्यापारं चालयति स्म। युवत्यौ काकतपुर-बालेश्वरनगरयोः स्तः। उभौ अपि सूचनाप्रौद्योगिक्याः क्षेत्रे कार्यं कुर्वतः। रूसदेशे आतङ्कवादिनाम् आक्रमणम्। मस्को नगरस्य सङ्गीतभवने अज्ञातबन्धुकधारकैः नागरिकेषु गोलिकाण्डं कृत्वा न्यूनातिन्यूनं 93 जनाः मृताः। 45,100 जनाः च घातिताः इति रूसी अधिकारिणा अवदन्। रूसदेशस्य ब्रिक्स क्षेत्रिकारस्य अनुसरणं कृत्वा अस्याः घटनायां सर्वे 11 शङ्किताः आरक्षिणा गृहीताः। भारत-भूटान मध्ये रेलयानं प्रचलिष्यति। भारत-भूटान देशयोः शुक्रवासरे ऊर्जाव्यापारः, डिजिटल सञ्चार, अन्तरिक्षं, कृषि च इति क्षेत्रेषु सहकार्यस्य अवगमनस्य आदानप्रदानं कृतम्। द्वयोः देशयोः मध्ये रेलसम्बद्धतां स्थापयितुं ज्ञापनपत्रम् अन्तिमरूपेण निर्धारितम् अस्ति। अरबसागरे भारतीयनौसेनायाः शक्तिप्रदर्शनम्। भारतीयनौसेनायाः मालीदेशस्य सामुद्रिकचोराणां विरुद्धं 40 घण्टानां दीर्घकालीन अभियानस्य अनन्तरं महती सफलता प्राप्ता अस्ति। एतदतिरिक्तं रुवेन इति जहाजस्य 17 सदस्याः अपि सुरक्षितरूपेण उद्धारिताः सन्ति। इति वार्ताः। धन्यवादः। जयतु भारतम्, जयतु संस्कृतम्।